अथ ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अथ अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च। एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्चरजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्यं रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्रब्राह्मकल्प जनुषाञ्च परायुषान्तु सुप्त प्रबोधन समास्ति तदापि सृष्टिः पञ्चाशशब्दमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्तते सौ तत्रान्त्यरात्रि जनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति जठरं समीयुः तदेदमेकार्णवमास विश्वम् तथैव वेशे फणिराजिशेषे जलैकशेषे भुवनेश्मशेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेद्यादिशदाखिलादौ त्वया प्रसुप्तं परिषुप्तशक्तिं व्रजेन तत्राखिल जीवधाम्ना चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्ति प्रथमप्रबुद्धा प्रबोधयत्वा किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेष्व सूक्ष्मात्मदया निजान्तस्थितेषु विश्वेषु तदर्थदृष्टिम् ततस्त्वदीयात् दयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम् निलीन निःशेष पदार्थमाला संक्षेपरूपं मुकुलायमानम् तदेततम्बोरुह कुड्मलन्ते कलेबरतोयपथे प्ररूढम् बहिर्निरीतं परितस्फुरद्भिः स्वधामभिर्ध्वान्तमलन्यकृन्तत् सम्पुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्य धृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धा किल वेदराशिः अस्मिन् परात्मन्ननुपात्मकल्पे स्वं त्वमित्तमुत्थापित पद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालय वास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ नवमं दशकं जगत्सृष्टिवर्णनं स्थितः स कमलोद्भवस्तव हि नोऽभिपङ्केरुके कुतस्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षण कुतूहलात् प्रतिदिशौ विवृत्ताननः चतुर्वदनतामगात् विगसदष्टदृष्ट्यम्बुजाम् महार्णव विगूर्णितं कमलमेव तत्केवलम् विलोक्य तदुपाश्रयन् तव तनुन्तु नालोकयन्
कयेश कमलोदरे महति निस्सहायो ह्यहम् कुतस्विदिदमम्बुजम् समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समरूढवान् प्रौढधीः स्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषन्न एकाग्रधीः समाधिबलमाददे भवननुग्रहैकाग्रही शतेन परिवत्सरै दृढसमाधिबन्धोल्लसत् प्रबोधविशदीकृतः स खलु पद्मिनि सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्ट परितुष्टदी भुजगभोगभागाश्रयम् किरीटमकुटोल्लसत् कटकहार केयूरयुग्मनिस्फुरितमेकलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभं गलतलोल्लसत् कौस्तुभम् वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शित प्रचुर वैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्या दृशोः कुरुष्व धियमाशु मे भुवन निर्मितौ कर्मटाम् इति द्रुहिण वर्णित स्वगुण बंहिमा पाहि माम् लभस्व भुवनत्रयी रचन दक्षतामक्षताम् गृहाणमदनुग्रहम् कुरु तपश्च भूयो विदे भवत्वकिल साधनी मयि च भक्तिरत्युत्कटेत्युदीर्य गिरमाददा मुदित चेतसौ वेदसम् शतं कृततपास्ततः स खलु दिव्य संवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजौ वायुना भगवद्बलविजृम्भितः पवनपातसि पीतवान् तथैव कृपया पुनः सरोजित् सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजा निर्मितौ तथा विद्ध कृपाबरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुतयोक्षितैरीक्षितैः नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ दशमं दशकं सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्धित बलोत् भवत्प्रसादात् अम्बोजयो निरसृजत् किल जीवदेहान् स्थास्नूनि भूर्गमयानि तथा तिरश्राम् जातिं मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मिमतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां स सृष्ट्वा उद्दाम तामस पदार्थविधानदूनः तेने त्वदीय चरणस्मरणौ विशुद्ध्यै तावत् ससज्ज मनसा सनकं सनन्दम् भूयः सनातन मुनिञ्च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भूमध्यतो जनिमृडो भवदेगदेशः नामानि मे कुरु पदानि च हा विरिञ्चेत् यादौ रुरोध किल तेन स रुद्रनामा एकादश वयतया च विभिन्नरूपं रुद्रौ विदाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजा विरचनाय च सादरन्तम्
रुद्राभिसृष्ट भयदाकृति रुद्रसङ्घ सम्पूर्यमान भुवनत्रय भीतचेताः मा प्रजासृज तपश्चर मङ्गलायेत्याचष्टतं कमलभू भवदीरितात्मा तस्यात सर्गरसिकस्य मरीचिरद्भिः तत्राङ्गिरः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत बृहश्च वसिष्ठ दक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकान् विसृजन्नत कर्दमञ्च वाणी विदाय विधिरङ्गज सङ्कुलोऽभूत् त्वद्बोधितैः सनक दक्ष मुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराण निवहानपि सर्वविद्याः कुर्वन् निजानन गणात् चतुराननोऽसौ पुत्रेषु तेषु विनिधाय स सर्ववृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमत देहमजो विभज्य स्त्रीपुंस भावमभजन् मनुतद्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्द मारुतपुरेश निरुन्धिरोगान् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकादशं दशकं सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुदमन्दिरेश मनोज्ञनैश्रेयः काननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वरः प्रापुरतीतकक्ष्याः भवत्तिदृक्षून् भवनौ विविक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवा दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोत्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयंस्ता नभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावत पार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्याकृपन् न्यगादीः त्वदीयभृत्यावत काश्यपातौ सुरारिवीरा उदितौ द्वौ सन्ध्या समुत्पादन कष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् रुषाण्यरुन्दान् निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियाक्ष्मां सलिले निमज्य चचार गर्वाद् विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयंस्त्वां भक्तैकदृश्यः कृपानिधेते निरुन्धिरोगान् मरुदालयेश नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ द्वादशं दशकं वराहावतारवर्णनं
भूम्युद्धरणवर्णनञ्च स्वायम्भुवो मनुरतो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगं व्यचिन्ति हा हा विभो जलमहन्य पिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणौ यतोऽस्य नासापुटात् समभव शिशोलरूपी अङ्गुष्ठमात्र वपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भत्तास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरता विधिरगात् सहसूनुभिस्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवे तजितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जित घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुभुर्भवन्तम् तत्स्तोत्रहर्षुलमनः परिनद्य भूयः तोयाशयौ विपुल मूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुख घोरघोनः तूर्णप्रदीर्ण जलदः परिघूर्ण दक्षिणा स्तोत्रोन्मुनीन् शिशिरयन् नवतेरितत्वम् अन्तर्जलन् तदनु सङ्कुल नक्रचक्रम् भ्राम्यत्तिमिङ्गिल कुलङ्कलुषोर्मिमालम् आविश्य भीषण रवेन रसातलस्तान् आकम्पयन् वसुमती मगवेशयस्त्वम् दृष्ट्वाथ दैत्य हतकेन रसातलान्ते संवेशितान् झटिति कूटकिटिर्विभो त्वम् आपातुकान् विगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधा मदधा सलीलम् अभ्युद्धरन्नत धरान् दशनाग्रलग्न मुस्ताङ्कुराङ्कित इवाधिकपीवरात्मा उद्धूत घोर सलिला जलदेरुदञ्चन् क्रीडावराहव पुरीश्वर पाहि रोगात् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ त्रयोदशं दशकं हिरण्याक्षवधवर्णनम् हिरण्याक्षन् तावद् वरद भवदेश हिरण्याक्षन् तावत् वरद भवदन् वेषन परम् चरन्तं सावर्ते पयसि निज जङ्घा परिमिते भवद्भक्तो गत्वा कपटपडुधीर्नारद मुनिः शनैरुचे नन्दन् तनुजमपि निन्दं स्तव बलम् समायावी विष्णु हरति भवदीया वसुमती प्रभो कष्टं किमिदमिति तेनाभिगतितः नदन् क्वासौ क्वासाविति समुनिना दर्शितपतः भवन्तं सम्प्रापद्धरणिधर मुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तं दितिसुदमवज्ञाय भगवन् महीन् दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधवाधाय प्रसभमुदयुक्ता मृदविदौ गदापानौ दैत्ये त्वमपि हि गृहीतोन्नत गतः नियुद्धेन क्रीडन् घटघटरवोद्गुष्टवियता
రణాలోకౌత్సుక్యాన్ మిలతి సురసంగే ధృతమముం నిరుంధ్య సంధ్యాత ప్రథమమితి ధాత్ర జగదిశే గదోన్మద్దే తస్మిన్ స్థవ ఖలు గదాయ దితిభువః గదాధాతాద్ భూమౌ జటితి పతితాయామహః భోః మృదుస్మేరాస్యస్త్వం ధనుజకుల నిర్మూలనచనం మహాచక్రం స్మృత్వా కరభువి తదానో రురుచిషే తతః శూలం కాల ప్రతిమ ఋషి దైత్యే విసృజతి త్వయిచ్ఛిందత్యేన కరకలిత చక్ర ప్రహరణాత్ సమారుష్టో ముష్ట్యా సఖలు విదుతం స్వాం సమతనోత్ గలన్మాయే మాయాస్త్వయి కిల జగన్ మోహనకరీః భవచ్చక్ర జ్యోతిష్కనలవని పాతేన విదుతే తతో మాయా చక్రే వితత ఘనరోషాంత మనసం గరిష్టాభిర్ముష్టి ప్రకృతిభిర్ విఘ్నంతమసురం స్వపాదాంకుష్టేన శ్రవణ పదమూలే నిరవధీః మహాకాయ సోయం తవ చరణ పాత ప్రమథితః గలద్రక్తో వక్త్రాత్ అపదదృశి బిశ్లాఘిత హతిః తదా త్వాముద్దామ ప్రమదబర విద్యోతి హృదయాః మునీంద్రాసాంద్రాభిస్తుతిభిరనుబన్ మునీంద్రాసాంద్రాభిస్తుతిభిరనుబన్నధ్వరతనుం త్వచిచ్ఛందో రోమస్వపి కుశ గణశ్చక్షుషి ఘృతం చతుర్హోతారోంఘ్రౌ సుగ్రపిద్వదనే చోదర ఇడ గ్రహ జిహ్వాయాంతే పరపురుష కర్ణ చమసాః విభో సోమో వీర్యం వరద కలదేశేభ్యో విభో సోమో వీర్యం వరద గలదేశేప్యుపసదః మునీంద్రైరిత్యాదిస్తవనముకరై మోదితమనాః మహీయస్యా మూర్త్యా విమలతర కీర్త్యా చ విలసన్ స్వదిష్ణ్యం సంప్రాప్త సుఖరస విహారి మధురిపో నిరుంధ్యారోగం మే సకలమపి వాతాలయపతే నారాయణాఖిల గురో భగవన్నమస్తే నారాయణాఖిల గురో భగవన్నమస్తే అథ చతుర్దశం దశకం కపిలోపాఖ్యానం సమనుస్మృత తావకాంగ్రియుగ్మః సమనుః పంకజ సంభవాంగ జన్మ నిజమంతరమంతరాయహీనం చరితంతే కథయన్ సుకన్నినాయ సమయే ఖలు తత్ర కర్దమాఖ్యః ద్రుహిణఛాయ భవస్తదీయ వాచా ధృతసర్గరసో నిసర్గరమ్యం భగవం స్వామయుతం సమాశిషేవే గరుడోపరి కాలమేఘకమ్రం విలసత్కేలి సరోజపాని పద్మం హసితోల్లసితాననౌ విభోత్వం వపురావిష్కురుషే స్మ కర్దమాయ స్తువతే పులకావృతాయ తస్మై మనుపుత్రీన్ దయితాన్న వాపి పుత్రీః కపిలం చ సుతం స్వమేవ పశ్చాత్ స్వగదిం చాప్యనుగృహ్య నిర్గతో భూః సమనుష్యత రూపయా మహిష్యా గుణవత్యా సుతయా చ దేవహూత్యా భవదీరిత నారదోపదిష్టః సమగాత్ కర్దమమాగతి ప్రతీక్షం మనునోపహృతాంచ దేవహూతిం తరుణీరత్నమవాప్య కర్దమోసౌ భవదర్శన నిర్వృతోపి తస్యాం దృఢశుశ్రూషణయా తదౌ ప్రసాదం సపునస్త్వదుపాసన ప్రభావాత్ దయితా కామ కృతే కృతే విమానే
वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमतव्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुकोऽन्यवास् वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुकोऽन्यवाप्सीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्यां कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मक वायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौगात् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ पंचदशं दशकं कपिलोपदेशः मतिरिह गुणसक्ता बन्धकृत्येष्वसक्ता त्वमृत कृदुपरुन्धे भक्तियोगस्तु शक्तिं महदनुगमलभ्य भक्तिरेवात्र साध्या कपिलतनुरिति त्वन् देवहूत्यै न्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूता यपि हृदपि दशाक्षी पुरुषः पञ्चविंशः इति विदित विभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वन् देवहूत्यै न्यगादीः प्रकृतिगतगुणौघैर्नाज्यते पुरुषोऽयं यदि तु सजति तस्यान् तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वन् देवहूत्यै न्यगादीः विमलमतिरुपातैरासनाद्यैर्मदङ्गं गरुडसमधिरूढन् दिव्यभूषायुधाङ्कं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वन् देवहूत्यै न्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिदोग प्रत्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वन् देवहूत्यै न्यगादीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशदिः गृहसक्तो यातनां मय्य भक्तः कपिलतनुरिति त्वन् देवहूत्यै न्यगादीः युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यं पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वन् देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाद्वोपकामी मयि निहितमकाम कर्म तूद्धक्पतार्थं कपिलतनुरिति त्वन् देवहूत्यै न्यगादीः इति सुविदितवेद्यान् देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्यां परम किमु बहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वन् त्वद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपादत् स्वभक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशं नाम पंचदशं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते।